పట్ట మురిసిపో వెంకట అందరి కన్నుల పంట, బాపట్ల కళ్యాణమంట. దూరాంతమంట మురిసిపో వెంకట అందరి కన్నుల పంట, శివ బాపట్ల కళ్యాణమంట. కైలాసగిరిపై సందోహమంట, భూలోకవాసుల పుణ్యాల పంట. కనివిని ఎరుగని. శివ శివ శంకరా మా మనసంతా నీవురా. అయ్యా శివయ్య, మా గుండెలో నువ్వయ్యా, నీకు కోటి కోటి దండాలయ్యా సాంబ శివయ్య. శివ శివ శంకరా మా మనసంత నీవురా. శివ శివ శంకరా మా మనసంత నీవురా. నీకు కోటి కోటి దండాలురా శంభో శంకరా. నీ కరుణ మాపై ఉండాలిరా బోళా శంకరా. అండా దండ నీవే హర హర కొండంత అండా గౌరీ శంకరా. అండా దండ నీవే హర హర కొండంత అండా గౌరీ శంకరా. మా బంగారు కొండ నీలకంఠుడా మా గుండె చప్పుడు నీవేరా. శివ శివ శంకరా మా మనసంత నీవురా. శివ శివ శంకరా మా మనసంత నీవురా. నీకు కోటి కోటి దండాలురా శంభో శంకరా. హర హర భవ హర భోగరల కంఠుడా, హర హర శుభకర కైలాస వాసుడా. దేవతలందరికీ అమృతమిచ్చావు, ఉప్పొంగే గరళాన్ని కంఠాన నిలిపావు. దేవతలందరికీ అమృతమిచ్చావు, ఉప్పొంగే గరళాన్ని కంఠాన నిలిపావు. వైరాగ్య భరితము హరణీ చరితము శివా. వైరాగ్య భరితము హరణీ చరితము నమ శివాయ. కాలనాగులనెన్నో మెడన చుట్టినావు, భూతనాథులవై శ్మశానం చేరావు. శివ శివ శంకరా మా మనసంత నీవురా. శివ శివ శంకరా మా మనసంత నీవురా. నీకు కోటి కోటి దండాలురా శంభో శంకరా. హర హర భవ హర భోగరల కంఠుడా, హర హర శుభకర కైలాస వాసుడా. అక్కమాదేవిని అక్కున చేర్చి శ్రీ సిద్ధరాముణ్ణి సిద్ధుణ్ణి చేశావు. ఆ పాతాళ గంగను నీదరికి చేర్చావు, భ్రమరాంబాదేవితో తోడై ఉన్నావు. ఘనమోక్షదాయక శ్రీశైల మల్లేశ శివ శివ. ఘనమోక్షదాయక శ్రీశైల మల్లేశ. కోరితే కొంగు బంగారమై నిలిచి నమ్మిన వారికి నట్టింట నిలిచావు. శివ శివ శంకరా మా మనసంత నీవురా. శివ శివ శంకరా మా మనసంత నీవురా. నీకు కోటి కోటి దండాలురా శంభో శంకరా. నీ కరుణ మాపై ఉండాలిరా బోళా శంకరా. అండా దండ నీవే హర హర కొండ దండ గౌరీ శంకరా. అండా దండ నీవే హర హర కొండంత అండా గౌరీ శంకరా. మా బంగారు కొండ నీలకంఠుడా మా గుండె చప్పుడు నీవేరా. శివ శివ శంకరా మా మనసంత నీవురా. శివ శివ శంకరా మా మనసంత నీవురా. నీకు కోటి కోటి దండాలురా శంభో శంకరా. అయ్యా శివయ్య, మా గుండెలో నువ్వయ్యా, నీకు కోటి కోటి దండాలయ్యా సాంబ శివయ్య. అయ్యా శివయ్య, మా గుండెలో నువ్వయ్యా, నీకు కోటి కోటి దండాలయ్యా సాంబ శివయ్య. అయ్యా శివయ్య, మా గుండెలో నువ్వయ్యా, నీకు కోటి కైలాసవాస పరమేశ ఈశా శివ శివ శంభో మనసా స్మరామి. శివాయ నమః కైలాసవాస. హర హర శంభో మనసా స్మరామి. నాగేంద్రహారాయ పరమేశ ఈశా శివ శివ శంభో మనసా స్మరామి. భస్మాంగరాగాయ పరమేశ ఈశా హర హర శంభో మనసా స్మరామి. త్రిలోచనాయ పరమేశ ఈశా శివ శివ శంభో మనసా స్మరామి. దిగంబరాయ పరమేశ ఈశా హర హర శంభో మనసా స్మరామి. మహేశ్వరాయ పరమేశ ఈశా శివ శివ శంభో మనసా స్మరామి. ఓంకార రూప పరమేశ ఈశా హర హర శంభో మనసా స్మరామి. గౌరీ వల్లభ పరమేశ ఈశా శివ శివ శంభో మనసా స్మరామి. నీలకంఠాయ పరమేశ ఈశా హర హర శంభో మనసా స్మరామి. పినాకపాణి పరమేశ ఈశా శివ శివ శంభో మనసా స్మరామి. సనాతనాయ పరమేశ ఈశా. హర హర శంభో మనసా స్మరామి. దివ్యాయ దేవాయ పరమేశ ఈశా. శివ శివ శంభో మనసా స్మరామి. జటాధరాయ పరమేశ ఈశా. హర హర శంభో మనసా స్మరామి. వృషధ్వజాయ పరమేశ ఈశా. శివ శివ శంభో మనసా స్మరామి. శ్రితపాపనాశాయ పరమేశ ఈశా. హర హర శంభో మనసా స్మరామి. లింగస్వరూపాయ పరమేశ ఈశా. శివ శివ శంభో మనసా స్మరామి. వాయులింగాయ పరమేశ ఈశా. హర హర శంభో మనసా స్మరామి. తేజోలింగాయ పరమేశ ఈశా. శివ శివ శంభో మనసా స్మరామి. పృథ్వీలింగాయ పరమేశ ఈశా. హర హర శంభో మనసా స్మరామి. ధ్యానం सिन्धूरारुण विग्रहां त्रिणयनां माणिक्य मौलिस्फुरत्तारा नायक शेखरां स्मितमुखीमापीन वक्षोरुहम् पाणिभ्याम् अळिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रती सौम्यां रत्नघटस्थरक्तचरणां ध्यायेत् परामम्बिका अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमाधिभिरावृतां मयूखै रहमित्येव विभावये भवानी ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्देम पद्मां वराङ्गीम् सर्वालङ्कारयुक्तां सकलमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीं सकुङ्कुमविलेपनामणिकचुम्बिकस्तूरिकां समन्दहसितेक्षणां ससरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम्बराम् जपाकुसुमभासुरां जपविधौ स्मरेदम्बिकाम्। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षु कोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदळिकस्थलशोभिता मुखचन्द्रकळङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारि नासाभरणभूषिता कदम्बमञ्जरी क्लुप्तकर्णपूर्णमनोहरा ताटङ्कयुगलीभूततपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकारद्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षद्दिगन्तरा निजसल्लापमाधुर्यविनिर्भर्त्सितकच्छपी मन्दस्मितप्रभापूरमज्जत्कामेश मानसा अनाकलितसादृश्य चुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमाणिलताफलकुचद्वयी लक्ष्यरोमलताधारतासमुन्नेय मध्यमा स्तनभारदळन्मध्यपट्टबन्धमणित्रया अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्यरसनादामभूषिता। कामेश ज्ञात सौभाग्यमार्दवोरुद्वयान्विता। माणिक्यमकुटाकार जानुद्वय विराजिता। इन्द्रगोप परिक्षिप्त स्मरतूणा भजङ्घिका। गूढगुल्फा कूर्म पृष्ठ जयिष्णु प्रपदान्विता। नखदीधिति सञ्छन्न नमज्जनतमो गुणा। पदद्वय प्रभाजाल पराकृत सरोरुहा। सिञ्जानमणि मञ्जीर मण्डित श्रीपदाम्बुजा। मराळी मन्दगमना महालावण्य सेवदिः। सर्वारुणा नवद्याङ्गी सर्वाभरणभूषिता। शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा। सुमेरुशृङ्गमध्यस्था श्रीमन्नगरनायिका। चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता। महापद्माटवी संस्था कदम्बवनवासिनी। सुधासागरमध्यस्था कामाक्षी कामदायिनी। देवर्षिगणसङ्घातस्तूयमानात्मवैभवा। भण्डासुरवधोद्युक्त शक्तिसेना समन्विता। सम्पत्करी समारूढ सिन्धुरव्रज सेविता। अश्वारूढाधिष्ठिता स्वकोटिकोटिभिरावृता। चक्रराजरथारूढ सर्वायुध परिष्कृता। गेयचक्ररथारूढ मन्त्रिणी परिसेविता। गिरिचक्ररथारूढ दण्डनाथ पुरस्कृता। ज्वालामालिनि काक्षिप्त वह्नि प्राकार मध्यगा। भण्ड सैन्यवधोद्युक्त शक्ति विक्रम हर्षिता। नित्या पराक्रमाटोपनिरीक्षण समुत्सुका। भण्डपुत्रवधोद्युक्त बाला विक्रमनन्दिता। मन्त्रिण्यम्बा विरचित विशङ्गवधतोषिता। विशुक्र प्राणहरण वाराही वीर्यनन्दिता। कामेश्वर मुखालोक कल्पित श्रीगणेश्वर। महागणेश निर्भिन्न विघ्नयन्त्र प्रहर्षिता। भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिणी। कराङ्गुलि नखोत्पन्न नारायण दशाकृतिः। महापाशुपतास्त्राग्नि निर्दग्धासुर सैनिका। कामेश्वरास्त्र निर्दग्ध सभण्डासुर शून्यका। ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभवा। हरनेत्राग्नि सन्दग्ध काम सञ्जीवनौषधिः। श्रीमद्वाग्भवकूटैक स्वरूप मुख पङ्कज। कण्ठादः कटिपर्यन्त मध्यकूटस्वरूपिणी। शक्तिकूटैकतापन्न कट्यधो भागधारिणी। मूलमन्त्रात्मिका मूलकूटत्रय कळेबरा। कुलामृतैक रसिका कुल सङ्केतपालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचार तत्परा। मूलाधारैक निलया ब्रह्मग्रन्थि विभेदिनी। मणिपूरान्तरुदिता विष्णुग्रन्थि विभेदिनी। आज्ञाचक्रान्तराळस्था रुद्रग्रन्थि विभेदिनी। सहस्राराम्बुजारूढा सुधा साराभिवर्षिणी। तटिल्लता समरुषिः षट्चक्रोपरि संस्थिता। महाशक्तिः कुण्डलिनी बिसतन्तुतनीयसी। भवानी भावना गम्या भवारण्यकुठारिका। भद्रप्रिया भद्रमूर्तिर्भक्त सौभाग्यदायिनी। भक्तप्रिया भक्तिगम्या भक्तिवस्या भयापहा। शाम्भवी शारदाराध्या सर्वाणी सर्मदायिनी। शाङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना। शातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा। निष्कारणा निष्कळङ्का निरुपाधिर्निरीश्वरा। नीरागारागमथनी निर्मदा मदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। निर्ममा ममता हन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। निःसंशया संशयघ्नी निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्नाशा मृत्युमधनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचिकुरा निरपाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचार शमनी दोषवर्जिता। सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मणि। माहेश्वरी महादेवी महालक्ष्मी मृडप्रिया। महारूपा महापूज्या महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा महैश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरवपूजिता। महेश्वर महाकल्प महाताण्डव साक्षिणी। महाकामेश महिषी महात्रिपुरसुन्दरी। चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटि योगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराजनिकेतना। पार्वती पद्मनयना पद्मरागसमप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञानघनरूपिणी। ध्यानध्यातृध्येयरूपा धर्मा धर्मविवर्जिता। विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। सदाशिवानुग्रहदा पञ्चकृत्यपरायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभ सहोदरी। उन्मेष निमिषोत्पन्न विपन्न भुवनावलिः। सहस्रशीर्ष वदना सहस्राक्षी सहस्रपात्। आब्रह्मकीट जननी वर्णाश्रम विधायिनी। निजाज्ञारूप निगमा पुण्या पुण्यफलप्रदा। श्रुतिसीमन्त सिन्दूरी कृतपादाब्जधूलिका। सकलागम सन्दोह शुक्ति सम्पुट मौक्तिका। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिकानादि निधन हरिब्रह्मेन्द्र सेविता। नारायणी नादरूपा नाम रूप विवर्जिता। ह्रीङ्कारी ह्रीमती हृद्या हेयोपाधेय वर्जिता। राजराजार्चिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणी रस्या रणत्किङ्किणि मेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा। काम्या कामकलारूपा कदम्ब कुसुमप्रिया। कल्याणी जगति कन्दा करुणा रससागरा। कलावती कलालापा कान्ता कादम्बरी प्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचल निवासिनी। विधात्री वेद जननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्र क्षेत्रज्ञपालिनी। क्षयवृद्धि विनिर्मुक्ता क्षेत्रपाल समर्चिता। विजया विमला वन्द्या वन्दारुजनवत्सला। वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाशविमोचनी। संहृता शेषपाषण्डा सदाचार प्रवर्तिका तापत्रयाग्निसन्तप्त समाह्लादन चन्द्रिका तरुणी तापसाराध्या तनुमध्या तमोपहा चितिस्तत्पदलक्ष्यार्धा चिदेकरसरूपिणी स्वात्मानन्दलवीभूत ब्रह्माद्यानन्द सन्ततिः परा प्रत्यक्चितिरूपा पश्यन्ती परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररस सम्पूर्णा जया जालन्धरस्थिता वोड्याणपीठनिलया बिन्दुमण्डलवासिनी रहो यागक्रमाराध्या रहस्तर्पणतर्पिता सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवता युक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिका रूपा श्रीकण्ठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयनी कुमुदाह्लादकौमुदी भक्तहार्ततमो भेद भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचामगोचरा चिच्छक्तिश्चेतना रूपा जडशक्तिर्जडात्मिका गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निःसीम महिमा नित्य यौवना मदशालिनी मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेय कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्तिः स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नളിनी शुभ्रू शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचनी खट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसान प्रियात्मकस्था पशुलोकभयङ्करी अमृतादिमहाशक्ति संवृता ढाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता काळरात्र्यादिशौचौघवृता स्निग्धौदनप्रिया महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रय संयुता वज्राधिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुडा न प्रीतमानसा समस्त भक्त सुखदा लाकिन्यम्बा स्वरूपिणी स्वाधिष्ठानाम्बुजगता चतुर्वक्त्र मनोहरा शूलाद्यायुध सम्पन्ना पीतवर्णातिगर्विता मेधोनिष्ठा मधुप्रीता वन्दिन्यादि समन्विता दध्यन्नासक्त हृदया ढाकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थि संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गौदनासक्तचित्ता साकिन्याम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संस्था हंसवती मुख्यशक्तिसमन्विता हरिद्रान्नैकरसिका हाकिनी रूपधारिणी सहस्रदल पद्मस्था सर्ववर्णोपशोभिता। सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना। पुलोमजार्चिता बन्धमोचनी बन्धुरालका। विमर्शरूपिणी विद्या वियदादि जगत्प्रसूः। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। कात्यायनी कालहन्त्री कमलाक्षनिषेविता। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा। मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी। मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी। माध्वीपानालसामत्ता मातृका वर्णरूपिणी। महाकैलासनिलया मृणालमृदुदोर्लता। महानीया दयामूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता। श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करी भूतकमला कोटिसेविता। शिरस्थिता चन्द्रनिभा फालस्त्रेन्द्रधनुप्रभा। हृदयास्थार विप्रख्या त्रिकोणान्तरदीपिका। दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलित दीर्घाक्षी दरहासोज्ज्वलन्मुखी। गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजन्मभूः। देवेशी दण्डनीतिस्था दहराकाशरूपिणी। प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता। कलात्मिका कलानाथा काव्यालापविनोदिनी। सचामररमा वाणी सव्यदक्षिणसेविता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः। अनेककोटि ब्रह्माण्ड जननी दिव्य विग्रहा। क्लीङ्कारी केवला गुह्या कैवल्य पददायिनी। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी। त्र्यक्षरी दिव्य गन्धाढ्या सिन्धूरतिलकाञ्चिता। उमा शैलेन्द्र तनया गौरी गन्धर्व सेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी। ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्त संवेद्या सत्यानन्दस्वरूपिणी। लोपामुद्रार्चिता लीला क्लुप्त ब्रह्माण्ड मण्डला। अदृश्या दृश्य रहिता विज्ञात्री वेद्यवर्जिता। योगिनी योगदा योग्या योगानन्दा युगन्धरा। इच्छा शक्ति ज्ञान शक्ति क्रिया शक्ति स्वरूपिणी। सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी। एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता। अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी। बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया। भाषारूपा बृहत्सेना भावा भावविवर्जिता। सुखाराध्या शुभकरी शोभना सुलभा गतिः। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा। राजत्कृपा राजपीठ निवेशित निजाश्रितः। राज्यलक्ष्मी कोशनाथा चतुरङ्ग बलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागर मेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधि विनिर्मुक्ता सदा शिवपतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गुणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेसी दक्षिणामूर्तिरूपिणी। सनकादिसमाराध्या शिवज्ञानप्रदायिनी। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी। नाम पारायण प्रीता नन्दि विद्या नटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। लास्य प्रिया लयकरी लज्जारम्भादिवन्दिता। भवदा वसुधा वृष्टिः पापारण्यतवानला। दौर्भाग्यतूलवातूला जराध्वान्तर विप्रभा। भाग्याब्धिचन्द्रिका भक्तचित्तकेकि घना घना। रोगपर्वतदम्भोणिर्मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना। अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गधात्री सुभगा त्र्यम्बिका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुराधर्षा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दार कुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी। प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्ड भैरवाराध्या मन्त्रिणी न्यस्तराजधूः। त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा। कपर्दिनी कलामाला कामधुक्कामरूपिणी। कलानिधिः काव्यकला रसज्ञा रससेवदिः। पुष्टा पुरातना पूजा पुष्करा पुष्करेक्षणा। परञ्ज्योतिः परन्धाम परमाणुः परात्परा। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी। छन्दःसारा शास्त्रसारा मन्त्रसारा तलोदरी। उदारकीर्तिरुद्धाम वैभवा वर्णरूपिणी। जन्म मृत्युजरा तप्त जन विश्रान्तिदायिनी। सर्वोपनिषदुद्घुष्टा शान्त्यतीत कलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा। कल्पना रहिता काष्ठा कान्ता कान्तार्धविग्रहा। कार्यकारण निर्मुक्ता कामकेळितरङ्गिता। कनत्कनकताटङ्का लीला विग्रहधारिणी। अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा। त्रयी त्रिवर्ग निलया त्रिस्था त्रिपुरमालिनी। निरामया निरालम्बा स्वात्मा रामा सुधाकृतिः। संसार पङ्क निर्मग्न समुद्धरण पण्डिता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्माधाराधनाध्यक्षा धनधान्य विवर्धिनी। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयो निर्योनि निलया कूटस्था कुलरूपिणी। वीरगोष्ठी प्रिया वीरा नैष्कर्म्यानादरूपिणी। विज्ञानकलना कल्या विदग्धा बैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्धस्वरूपिणी। सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वा पद्विनिवारिणी। स्वस्था स्वभाव मधुरा धीरा धीर समर्चिता। चैतन्यार्घ्य समाराध्या चैतन्य कुसुम प्रिया। सदोदिता सदा तुष्टा तरुणादित्य पाटला। दक्षिणा दक्षिणाराध्या दरस्मेर मुखाम्बुजा। कौलिनी केवला नर्घ कैवल्य पददायिनी। स्तोत्र प्रिया स्तुतिमती श्रुति संस्तुत वैभवा। मनस्विनी मानवती महेशी मङ्गलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी विरागिणी। प्रगल्भा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी। शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधरसुता धन्या धर्मिणी धर्मवर्धिनी। लोकातीता गुणातीता सर्वातीता शमात्मिका। बन्धूककुसुम प्रख्या बाला लीला विनोदिनी। सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी। सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा। बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी। ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा। अनघाद्भुत चारित्रा वाञ्छितार्थप्रदायिनी। अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी। अव्याज करुणामूर्तिरज्ञानध्वान्तदीपिका। आबालगोपविदिता सर्वानुल्लङ्घ्य शासना। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्याः नाम्नां साहस्रकं जगुः। इत्येतन्नाम सहस्रं कथितं ते घटोद्भव। रहस्यानां रहस्यं च ललिता प्रीतिदायकम्। सर्वापमृत्युशमनं कालमृत्युनिवारणम्। सर्वज्वरार्तिशमनं दीर्घायुष्यप्रदायकम्। अनेन सदृशं स्तोत्रं न भूतं न भविष्यति। सर्वरोगोपशमनं सर्वसम्पत्प्रवर्धनम्। पुत्रप्रदमपुत्राणां पुरुषार्थप्रदायकम्। इदं विशेषात् श्रीदेव्या स्तोत्रं प्रीतिविधायकम्। जपे नित्यप्रयत्नेन ललितोपास्ति तत्परः। प्रातः स्नात्वा विधानेन सन्ध्याकर्म समाप्य च। पूजागृहं ततो गत्वा चक्रराजं समर्चयेत्। विद्यां जपेत् सहस्रं वा 300 शतमेव वा। रहस्य नाम साहस्रमिदं पश्चात् पठेन्नरः। जन्म मध्ये सकृच्छापि यये तत्पठते सुधिः। तस्य पुण्यफलं वक्ष्ये शृणु त्वं कुम्भसम्भव। गङ्गादि सर्वतीर्थेषु यस्नायात् कोटिजन्मसु। कोटिलिङ्ग प्रतिष्ठां च यः कुर्याद विमुक्तके। कुरुक्षेत्रे तु यो दद्यात् कोटिवारं रविग्रहे। कोटिः सुवर्णभाराणां श्रोत्रियेषु द्विजन्मसु। यः कोटिहयमेधानाम् आहरेत् गाङ्गरोधसि। अचरेत् कूपकोटिर्यो निर्जले मरुभूतले। दुर्भिक्षे यः प्रतिदिनं कोटि ब्राह्मण भोजनम्। श्रद्धया परया कुर्यात् सहस्रं परिवत्सरान्। तत्पुण्यं कोटिगुणितं भवेत् पुण्यमनुत्तमम्। रहस्य नाम साहस्रे नाम्नोऽप्येकस्य कीर्तनात्। रहस्य नाम साहस्रे नामैकमपि यः पठेत्। तस्य पापानि नश्यन्ति महान्त्यपि न संशयः। नित्यकर्माननुष्ठाना निर्निषिद्ध करुणादपि। यत्पापं जायते पुंसां तत्सर्वं नश्यति ध्रुवम्। बहुनात्र किमुक्तेन शृणु त्वं कलसीसुत। अत्रैव नाम्नो या शक्तिः पातकानां निवर्तने। तन्निवर्त्यमघं कर्तुं नालं लोकाश्च दुर्दश। यस्त्यक्त्वा नाम साहस्रं पापहानिमभीप्सति। स हि सीतनिवृत्त्यर्थं हिमशैलं निषेवते। भक्तो यः कीर्तये नित्यमिदं नाम सहस्रकम् तस्मै श्रीललिता देवी प्रीताभीष्टं प्रयच्छति। अकीर्तयन्निदं स्तोत्रं कथं भक्तो भविष्यति। नित्यं सङ्कीर्तनाशक्तः कीर्तयेत् पुण्यवासरे। सङ्क्रान्तौ विषुवे चैव स्वजन्मत्रितये नवम्यां वा चतुर्दश्यां सितायां शुक्रवासरे कीर्तये नाम साहस्रं पौर्णमास्यां विशेषतः। पौर्णमास्यां चन्द्रबिम्बे ध्यात्वा श्रीललिताम्बिकाम् पञ्चोपचारैः सम्पूज्य पठेन्नाम सहस्रकम्। सर्वे रोगाः प्रणश्यन्ति दीर्घायुष्यम् च विन्दति। अयमायुष्करो नाम प्रयोगः कल्पचोदितः। ज्वरार्तं शिरसि स्पृष्ट्वा पठेन्नाम सहस्रकम्। तत्क्षणात् प्रशमं याति शिरस्तादो ज्वरोऽपि च। सर्वव्याधिनिवृत्त्यर्थं स्पृष्ट्वा भस्म जपेदिदम्। तद्भस्मधारणादेव नश्यन्ति व्याधयः क्षणात्। जलं सम्मन्त्र कुम्भस्थं नाम साहस्रतो मुने। अभिषिञ्चेद्ग्रहग्रस्तान् ग्रहान् नश्यन्ति तत्क्षणात्। सुधासागर मध्यस्थान् ध्यात्वा श्रीललिताम्बिकाम् यः पठे।